श्लोकपञ्चशतिलो स्तुतिशतकम्। पाण्डित्यं परमेश्वरि स्तुतिविधौ नैवाश्रयन्ते गिरां वैरिञ्चान्यपि गुम्फनानि विगलद्गर्वाणि सर्वाणि ते। स्तोतुं त्वां परिफुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचाली कुरुते तथापि नितरां त्वत्पादसेवादरः। तापिञ्छस्तबकद्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमोमुषे पुररिपोर्वामाङ्कसीमाजुषे। कम्पातीरमुपेयुषे कवयतां जिह्वापुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे। ये सन्ध्यारुणयन्ति शङ्करजटाकान्तारचन्द्रार्भकं सिन्धूरन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे। पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममी पायासु परमेश्वरप्रणयनी पादोद्भवा पांसवः। कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कामारे अनुरागसिन्धुमधिकं कल्लोलितं तन्वती। कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते। कामाक्षीणपराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचिप्रक्षालिता सान्तरा। वामाक्षी जनमौलिभूषणमणि वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे। श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनामानने सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी। मारारातिमनोविमोहनविधौ काचित्तमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम्। प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन्। काळिन्दीलहरिदशां प्रकटयन् कम्रां नाभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः। तन्द्राहीनतमालनीलसुषमैः तारुण्यलीलागृहैः तारानादकिशोरलाञ्छितकचैस्ताम्रारविन्देक्षणैः मातः संश्रयतां मनो मनसिज प्रागल्भ्यनाडिन्धमैः कम्पातीरचरैर्घनस्तनभरैः पुण्याङ्कुरैः साङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति। तेजस्सञ्चयपाटवेन किरणान् उष्णद्युतेर्मुष्णति। काञ्चीमध्यगतापि दीप्तिजननि विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि मनसां निर्वापिका दीपिका। कान्तैः केसरुचाञ्चयैः भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयोर्नेत्रद्विषापत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमध्यमहामणिर्विजयते काचित् कृपा कन्दली। राकाचन्द्रसमानकान्तिवदना नागाधिराजस्तुता मूकानामपि कुर्वती सुरधुनी निकासवाग्वैभवम्। श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपते राकारिणी राजते। जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी। आश्चर्यं बहुखेलनं वितनुते नैश्चर्यमा बिभ्रति कम्पायास्तटसीम्नि कापि तटिनी कारुण्यपाथोमयी। ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भावके रेखा यत्कचसीम्नि शेखरदशा नैसाकरी गाहते। औन्नत्यं मुहुरेति येन समहान् येनासकः सानुमां कम्पातीरविहारिणा ससरणा स्तेनैव धाम्ना वयम्। अक्ष्णोस्तस्तनयो श्रियश्रवणयोर्बाह्वोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यं पयो जन्मने। माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्रेपयन् काञ्चीसीम्नि च कास्ति कोऽपि कविता सन्तानबीजाङ्कुरः। खण्डं चान्द्रमसं वतंसमनिशं काञ्चीपुरे खेलनं कालायच्छवितस्करीं तनुरुचिं कर्णे जपे लोचने। तारुण्योष्मनखं पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादये अम्बिके। तन्मानं निजकेलिसौधसरणिं नैसर्गिकीणां गिरां केदारं कविमल्लसूक्तिलहरि सस्यश्रियां शाश्वतम्। अंहो वञ्चनचञ्चुकिञ्चन भजे काञ्चीपुरीमण्डनं पर्यायच्छविपाकशासनमणेः पौष्पेशवं पौरुषम्। आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालङ्क्रियमाणपङ्कजवनि वैरागमप्रक्रिया। मुग्धस्मेरमुखी घनस्तनतटि मूर्च्छालमध्याञ्चिता काञ्चीसीमनि कामिनी विजयते काचिज्जगन्मोहिनी। यस्मिन्नम्ब भवत्कटाक्षरजनि मन्देऽपि मन्दस्मितज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनं। द्राक्षामाक्षिकमाधुरी मदभर व्रीडाकरी वैखरी कामाक्षी स्वयमातनोत्यभिसृतिं वामे क्षणे वक्षणात्। काळिन्दी जलकान्तयस्मितरुचिस्वर्वाहिनी पाधसी प्रौढध्वान्तरुचस्फुटधरमहो लौहित्यसन्ध्योदये। माणिक्योपलकुण्डलां सुशिखिनि व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षी राजन्ति ते। कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कचबररसच्चन्द्रा चन्द्रावतं सधर्मिणी। कविकुलगिरस्रावं स्रावं मिलत्पुलकाङ्कुरा विरचितः शिरः कम्पा। कम्पातटे परिशोभते। सरसवचसां वीची नीची भवन्मधुमाधुरीं भरितभुवना कीर्ति मूर्तिन्मनोभवजित्वरी जननी मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितम् भ्रमरितसरित्कूले नीलोत्पलप्रभयाभया नतजनतमखण्डी तुण्डीरसीम्नि विजृम्भते अचलतपसामेकः पाकप्रसूनसरासना प्रतिभटमनोहारी नारी कुलैकशिखामणिः मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्तापिञ्छाभा स्तमः परिपन्थिनः कुचभरणता कुर्युर्भद्रं कुरङ्गविलोचनाः कलितकरुणः काञ्चीभाजा कपाली महोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्तलबन्धुरा रुचिररुचिभिस्तापिञ्छ श्रीप्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथा कलितरतयः काञ्ची लीलाविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयासुर्मे कुरङ्गविलोचनाः कुसुमविशिखाराते रक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डास्तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानानाम् अरुन्दुतशेखराः नयनशरणे निदीयां सह कदानुभवन्ति मे तरुणजलदश्यामा शम्भोस्तपःफलविभ्रमाः अचरममिषुं दीनं मीन्नध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदशसदसामन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननी भुवने चङ्क्रम्येऽहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैर्दुष्टैर्धनैरुदरं भरिः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमति मयि ते किञ्चित् काञ्चीपुरी मणिदीपिके मुनिजनमनःपेटीरत्नं स्फुरत्करुणानटी विहरणकलागेहं काञ्चीपुरी मणिभूषणं जगति महतो मोहव्याधे नृणां परमौषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भतां मुनिजनमनोधाम्ने धाम्ने वचोमय जाह्नवी हिमगिरितटप्राग्भाराय अक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचनत्रितया सरसक्रीडा सौधाङ्गणाय नमो नमः। मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाख्यपयोनिधेः सुचरितफलं काञ्चीभाजो जनस्य पचेळिमम्। हिमशिखरिणो वंशस्यैकं मतं समुपास्महे। प्रणमनदिनारम्भे कम्पानदीसखितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः। प्रतिभटमहाप्रौढा प्रोद्यत्कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वरकन्यके। समितजडिमारम्भा कम्पातटीनिकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला। फलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी। मम तु धिषणा पीड्या जाड्यातिरेक कथं त्वया कुमुदसुषमा मैत्री सम्यक् वतंसितकुन्तलां। जगति समितस्तम्भां कम्पानदीनिलयामसौ स्रयति हि गलस्तन्द्रा चन्द्रावतं सधर्मिणी। परिमलपरीपाकोद्रेकं पयोमुचिकाञ्चने शिखिरिणि पुनर्द्वैधीभावं शशिन्यरुणातपम्। अपि च जनयन् कम्भो लक्ष्मीम् अनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः। पुरदमयितुर्वामोत्सङ्ग स्थलेन रसज्ञया सरसकविता भाजां काञ्चीपुरोदरसीमया। तटपरसरैर्निहाराद्रे वचोभिरकृत्रिमैः किमिव न तुलामस्मच्छेतो महेश्वरी गाहते। नयनयुगलीमास्माकीनां कदा सुफले ग्रहीं विदधति गतौ व्याकुर्वाणा गजेन्द्र चमत्क्रियां। मरकतरुचो माहेशाना घनस्तननमृताः सुकृतविभवः प्राञ्चा काञ्चीवतं सदुरन्धराः। मनसि जयसः पारम्पर्यं मरन्दझरीश्रुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं। मधुरललितं मत्कं चक्षुर्मनीषि मनोहरं पुरविजयिना सर्वस्वं तत्पुरस्कुरुते सदा। शिथिलततमोलीलां नीलारविन्दविलोचनां दहनविलसत्फालां श्रीकामकोटिमुपास्महे। करधृतलसत्शूलां कालारिचित्तहरां परां मनसि जकृपालीलां लोलालकामलिके क्षणां। कलालीलाशाला कविकुलवचः कैरववनी शरज्योत्स्नाधारा ससदरशिशुश्लाघ्यमुकुटी। पुनीतेन कम्पा पुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषी। नमस्तन्नम्रेभ्यः स्तनगरिमगर्वेण गुरुणा ददानेभ्यश्चूडा भरणममृतस्यन्दिशिशिरं सदा वास्तव्येभ्यः सविधभुवि कम्पाख्यसरितो यशो व्यापारेभ्यः सुकृतविभवेभ्यो पशुपते। असूयन्ती काचिन्मरकतरुचो नाकिमुकुटी कदम्बं चुम्बन्ती चरणनखचन्द्रांशुपटलैः तमोमुद्रां विद्रावयतु मम काञ्चीनिलयना हरोत्सङ्ग श्रीमन् मणिगृहमहादीपकलिका। अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारेस्तारल्यं मनसि जनयन्ती स्वयमहो गलत्कम्पा परिलसति कम्पा परिसरे। सुधाडिण्डीरश्री स्मितरुचिषु तुण्डीरविषयं परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्रा स्तबकयतु मे काङ्क्षिततरुं दृशामयि सानीनां सुकृतफलपाण्डित्यगरिमा। कृपाधाराद्रोणी कृपणधिषणानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोत्तं सकलिका पराकाञ्चीलीला परिचयवती पर्वतसुता गिरां नीवी देवी गिरिशपरतन्त्रा विजयते। कवित्वश्रीकन्द सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेषां विषमशरवीरध्वजपटी सखी कम्पा नद्याः पदहसितपादोजयुगली पुराणी पायान्नः पुरमथनसाम्राज्यपदवी। दरिद्राणां मध्ये दरदलिततापिञ्छसुषमा स्तनाभोगक्लान्ता स्तरुणहरुणाङ्काङ्कितकचाः हराधीना नानाविबुधमुकुटीचुम्बितपदा कदा कम्पातीरे कथय विहरामो गिरिसुते। वरिवर्तुस्ते मा त्वयि मम गिरां देवि मनसो नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा। क्षणात्ते कामाक्षि भ्रमरसुषमा शिक्षणगुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदां नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी सरिद्वीची नीचीकरणा पटुरास्ये मम सदा। पुरास्थान्मे भूया प्रशमनपरस्तान्मम रुजां प्रचारस्ते कम्पातटविहृदि सम्पादिनि दृशोः इमां याच्नामूरी कुरु सपति दूरी कुरुस्तमः परिपाकं मत्कं सपदि बुधलोकं च नय माम्।